येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य नमस्कृतं तदुक्तिः तदुक्तिः परिभाव्य च परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। विरच्यते। तर्हि अत्र वयम् एतावत्पर्यन्तं दृष्टवन्तः आपत्यस्य च तद्धिते अनाति इति सूत्रपर्यन्तं ह्यः दृष्टवन्तः। अलः परस्य अपत्य यकारस्य लोपः स्यात् तद्धिते इति। महोदय अत्र आपत्यस्य इति कथं नाम अपत्यस्य विवक्षायामिति अग्रे तत्र किमस्ति हलः परस्य आपत्यस्य अपत्यसम्बन्धी एकनिमेषः एतत् किं सूत्रमस्ति आपत्यस्य च तद्धिते अनाति अलः परस्य आपत्ययकारस्य अपत्यसम्बन्धी यकारस्य इति स्यात्। एकनिमेषः कौमुद्यां मनोरमायां किमस्ति अपत्यार्थक इत्यर्थे आपत्यशब्दः अपत्यार्थक यकारस्य इत्यर्थे आपत्यस्य अपत्यार्थक यकारस्य इत्यर्थः अपत्यार्थक इत्यर्थे आपत्यशब्दः। इदमपि तद्धितमेव। आमाम् आम् आम् निश्चयेन। यूनि लुक् इति सूत्रं यूनि लुक् इति अस्ति। यूनि लुक् इत्यत्र इदानीं ततः वयम् आरम्भं कुर्मः। यूनि लुक् इत्यत्रापि प्राग्दीव्यत इति अनुवर्तते। अनन्तरं ज्ञाप्रातिपदिकात् इत्यपि अस्ति प्रत्ययः इत्यपि तत्र अस्ति। अचि इति शब्दः अपि तत्र अनुवर्तते। गोत्रे अलुक् अचि इति वयम् इदानीं पठितवन्तः। तस्मात् सूत्रात् अचि इति अनुवर्तते। एवं अनुवृत्ति भवति यूनि लुक् इत्यत्र अचि प्राग्दीव्यतः ज्ञाप्रातिपदिकात् प्रत्ययः इत्यादि। आम स्क्रीन शेयर करोमि। तर्हि एतावत् अनुवृत्तिः अस्ति एतस्य अजादौ प्राग्दीव्यतीये विवक्षिते इति अत्रापि अर्थः भवति। अचि इति अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते युव प्रत्ययस्य लुक् स्यात् इति। लुक् प्रकरणमेव अग्रेपि गच्छति। लुक् प्रकरणमेव लुक् लोपविधायक सूत्रमस्ति एतत्। तत्र एवमस्ति। एकवारं सूत्रार्थं पश्यामः। अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते युव प्रत्ययस्य लुक् स्यात्। पूर्वमपि आगतं युव प्रत्ययस्य लुक् वयं गोत्र प्रत्ययस्य लुक् इत्यादि। अत्र युव इति जीवति तु वंशे युवा इति एकं सूत्रं। किमस्ति जीवति तु वंशे युवा इति। यदा प्रपितामहः जीवति तर्हि चतुर्थपीढी तं दर्शयितुं युवा संज्ञा इति अस्ति। जीवति तु वंशे युवा इति। यदा प्रपितामहः पितामहः पिता पुत्रः एवं चतस्राः परम्पराः एवं पीढी। तर्हि तत्र जीवति वंशे तु सूत्रम् आगच्छति अग्रे। एतानि सर्वाणि सूत्राणि यानि सूत्राणि मया इदानीम् अत्र उच्यन्ते तानि सर्वाणि सूत्राणि अग्रे अस्माभिः विस्तृतेन रूपेण पठितुं तु भवत्येव। तत्र कोऽपि संशयः नास्ति। केवलं सूचनार्थं वदामि। जीवति तु वंशे युवा इति सूत्रेण युवसंज्ञा विधीयते। युवसंज्ञाविधायकं सूत्रमस्ति तत्। जीवति तु वंशे युवा इति सूत्रमस्ति। तर्हि तत्र युव इति अर्थे युवार्थे प्रत्ययाः भवन्ति। तर्हि तादृश युव प्रत्ययस्य लुक् लोपः स्यात् इति सूत्रस्य अर्थः। अर्थात् अजादौ
प्राग्दिव्यतीये प्रत्यये विवक्षिते अग्रे प्राग्दिव्यतीय प्रत्यये विवक्षिते यदि विवक्षा अस्ति चेत् तत्र किं भवति युव प्रत्ययस्य लुक् स्यात् इति तत्र तस्य उदाहरणं वयं पश्यामः सामान्यं तत्र पूर्वोक्तप्रकारेणैव अत्रापि भवति ग्लुचुको नाम कश्चित् कस्यचित् नाम अस्ति ग्लुचुकः ग्लुचुकः इति एकः तस्य गोत्रापत्यं ग्लुचुकायनिः इति भवति तस्य गोत्रापत्यं भवति ग्लुचुकायनिः तत् कथं भवति इति वयं प्रक्रियां पश्यामः तत्र मूलशब्दः अस्माभिः अन्वेष्टव्यः निष्पन्नः निष्पत्त्यर्थं शब्दः अस्ति ग्लौचुकायनः इति शब्दः उदाहरणमस्ति अस्य ग्लौचुकायनः इति शब्दः तर्हि तस्य कृते प्रक्रिया किञ्चित् दीर्घा अस्ति तदिदानीं वयं पश्यामः तत्र आरम्भः कुतः ग्लुचुक इति शब्दात् आरम्भं कुर्मः ग्लुचुकः ग्लुचुको नाम कश्चन ग्लुचुको नाम कश्चन तस्य किं भवति तस्य गोत्रापत्यम् इत्यर्थे अस्मदा ग्लौचुकायनः इति शब्दस्य अर्थः अस्ति किं ग्लुचुकस्य युवापत्यस्य छात्रः इति अस्ति ग्लुचुकस्य युवा अपत्यस्य छात्रः ग्लौचुकायनः इति किञ्चित् दीर्घम् अस्ति ग्लुचुकः तस्य युवा अपत्यस्य छात्रः इति ग्लौचुकायनः इति शब्दः प्रक्रियां पश्यामः ग्लुचुकस्य गोत्रापत्यम् इति आरम्भः ग्लुचुकस्य गोत्रे जातः ग्लुचुकस्य गोत्रापत्यम् इत्यर्थे किं भवति ग्लुचुकशब्दात् गोत्रापत्यम् इत्यर्थे फिन् फिन् इति प्रत्ययः भवति फिन् इति प्रत्ययः भवति फिन् इति उच्चारणं योग्यं नास्ति अहं जानामि परन्तु फिन् इति वदति चेदेव भवन्तः अवगन्तुं शक्नुवन्ति भिन् इति अहं वदामि चेत् न अवगच्छति एक्चुअली तत्र लिखितमस्ति एक्चुअली फ इति वर्णः अस्माकं संस्कृतभाषायां नास्ति फ इति वर्णः नास्ति वस्तुतः फा अस्ति तत् तर्हि फा अस्ति चेत् फिन् इति प्रत्ययः भवति परन्तु वयं बहुभ्यः वर्षेभ्यः फा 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 इति उच्चारणं कृत्वा तद् फलम् इत्यादिकं जनाः वस्तुतः फलमस्ति परन्तु फलमित्येव सर्वे वदन्ति एवम् आफ्रिका इति लिखति चेत् अदि आफ्रिका इति लिखति अनन्तरम् आफ्रिका इति पठामः वयं कालिफोर्निया इति लिखामः अनन्तरं कालिफोर्निया इति पठामः तर्हि एवमेवं किं जातम् अस्माकं मनसि अयं वर्णः फ जातः परीक्षाफल इति वदन्ति परीक्षाफलम् इति न वदन्ति सो फिन् प्रत्ययः भवति अत्र तस्य प्रत्ययस्य किं भवति नकारः इति भवति तत् सूत्रमस्ति प्राचाम् अवृद्धात् फिन् बहुलम् इति सूत्रं तत्र अस्ति मनोरमायां वयं पश्यामः मनोरमां पश्यतु तत्र पश्यतु एतत् सूत्रं प्राचाम् अवृद्धात् फिन् बहुलम् इति एतेन तत्र फिन् प्रत्ययः भवति तत्र तस्य फिन् प्रत्ययः भवति चेत् तत्र नकारस्य लोपः भवति फि इत्यस्य तत्र ठकारः भवति तस्य आयनेयीनीयः इति सूत्रं तत्पूर्वमपि आगतम् आयनेयीनीयसूत्रेण तत्र आयन इति आदेशः आयन आदेशः तर्हि फि इत्यस्य इकारः तु अस्ति एव तत्र तर्हि आयनि इति भवति अर्थात् फि इत्यस्य स्थाने आयनि तो किं जातम् इदानीं ग्लुचुक आयनि इति अभवत् ग्लुचुक आयनि ग्लुचुक आयनि इति स्थिते तत्र किं भवति ग्लुचुकायनि इति शब्दः भवति तत्र दीर्घः भवति एस्यति च इति अकारलोपः भवति ग्लुचुकायनि इति शब्दः भवति तर्हि ग्लुचुकस्य गोत्रापत्यम् इत्यर्थे इदानीं शब्दः निष्पन्नः कः शब्दः ग्लुचुकायनिः इति शब्दः ग्लुचुकायनिः इति शब्दः भवति इत्युक्ते
ग्लुजुकस्य गोत्रापत्यम् इति अभवत्। तस्य पुनः किं भवति अग्रे तत्र तदेव उक्तं, तत्र ग्लुजुकस्य गोत्रापत्यं ग्लुजुकायनिः वक्ष्यमाणः फिन् तदुक्तम् अस्माभिः। ततः युवापत्यम् इत्यर्थे, ततः यूनि अण्, तदेव टेक्स्ट पश्यतु एकवारं, टेक्स्ट मध्ये वक्ष्यमाण फिन् तस्य प्रक्रिया जाता, तदस्माभिः कृतम् इदानीं। तर्हि ग्लुजुकायनि इति शब्दात्, ततः इत्युक्ते ग्लुजुकायनि इति शब्दात् यूनि, यूनि इत्युक्ते युवापत्यम् इत्यर्थे, यूनि इत्युक्ते युवापत्यम् इत्यर्थे किं भवति, तत्र अण् प्रत्ययः भवति। इति तस्यापत्यम् इति ग्लुजुकायन ग्लुजुकायनि ततः अपत्य अर्थे युवापत्यम् इत्यर्थे तत्र अण् अण् प्रत्ययः भवति। इदानीं किं भवति, ग्लुजुकस्य गोत्रे जातः ग्लुजुकायनि, ग्लुजुकायनेः अपत्यं, ग्लुजुकायनेः अपत्यम् इत्यर्थे तस्य अपत्यम् इति सूत्रेण अण् प्रत्ययः। तर्हि किं रूपं भवति, तत्र ग्लौचुकायनः इति रूपं भवति। कथं माने ग्लुजुकायनि प्लस् अण्, नकारस्य लोपः, अकारः अवशिष्यते। ग्लौचुकायिनि अ, सॉरी ग्लुजुकायनि अ, यदि अकार नित् अस्ति इति कृत्वा आदिवृद्धि, एक प्रक्रिया मया वक्तुं विस्मृतवान् अहं, तदेव अर्थात् तद्धितेषु अचामादेः इति आदिवृद्धि। तर्हि किं भवति, ग्लौचुकायनि इति भवति। ग्लुचुकायनि अ, तद्धितेषु अचामादेः इति आदिवृद्धि, ग्लौचुकायनि अ, ग्लौचुकायनि अ, यस्यति च इति इकारस्य लोपः, ग्लौचुकायन अ, ग्लौचुकायन इति शब्दः, ग्लौचुकायन इति शब्दः। पश्यतु इदानीं किं जातं, ग्लौचुकायन इति शब्दः जातः। तो प्रक्रिया द्वयं जातम् इदानीम्। एकं तु ग्लुजुकस्य गोत्रे जातः इति ग्लुजुकायनि, ग्लुजुकायनेः अपत्यं युवापत्यं, ग्लुजुकायनेः अपत्यं युवापत्यम् इत्यर्थे तत्र किं जातं, ग्लौचुकायनः इति शब्दः जातः। इदानीं ग्लौचुकायन शब्दात् तस्य छात्रः, ग्लौचुकायनस्य छात्रः इत्यर्थे तस्य इदम् इति अणि अण् प्रत्ययः भवति। पुनः अण् प्रत्ययः किं भवति, विवक्षा भवति। कस्य विवक्षा अस्ति इदानीम् अग्रे, ग्लौचुकायनस्य छात्रः, ग्लौचुकायनस्य तस्य छात्रः इति, ग्लौचुकायनस्य छात्रः इति यदा विवक्षा भवति तदा यूनि लुक् इति सूत्रेण युवापत्यम् इति पूर्वम् अस्माभिः अण् प्रत्ययः कृतः, तस्य अण् प्रत्ययस्य लुक् लोपः भवति। अभी पहले फिन् प्रत्ययः, तदनन्तरम् अण् प्रत्ययः, इदानीं द्वितीय अण् प्रत्ययस्य विवक्षा। तर्हि मध्ये यः अण् प्रत्ययः उक्तः तस्य अपत्यम् इति, तस्य अण् प्रत्ययस्य यूनि लुक् इति सूत्रेण लुक् लोपः भवति। ज्ञातम्? ग्लुचुकायनि, ग्लुचुकायनि इति शब्दात् युवापत्यम् इत्यर्थे अण् प्रत्ययः, ग्लौचुकायनः, ग्लौचुकायन शब्दात् तस्य छात्रः इत्यर्थे पुनः अण् प्रत्ययः,
परन्तु तदा अण्प्रत्ययः भवति चेत् पूर्वतन अण्प्रत्ययस्य लोपः भवति। कारण यदा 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 ग्लौचुकायनस्य छात्रः इति विवक्षा भवति तस्मिन् समये किं भवति? अजातिप्रत्ययः परे अस्ति, अण् इति प्रत्ययः अजातिप्रत्ययः परे अस्ति, प्राग्दिव्यतीय अर्थे अस्ति। तर्हि किं भवति? तत्र युवप्रत्ययस्य लोपः भवति। युवप्रत्ययस्य लोपः भवति चेत् अयं पूर्वमपि ग्लुचुकाय न भवति, क्योंकि आदिवृद्धि निर्गच्छति। ततः अण्प्रत्ययं निमित्तीकृत्य आदिवृद्धिः अस्ति ग्लौचुकायनः इति। परन्तु भवताम् एक अण्प्रत्ययः निर्गतः, लुक् लोपः जातः, तर्हि निमित्तापाये नैमित्तिकस्यापि अपायः। तर्हि पुनः किं जातं? ग्लुचुकायन। सो ग्लुचुकायन अण्, एक अण् इदानीम् अस्ति अस्माकं हस्ते, तस्य छात्रः इत्यर्थे अण् अस्ति, युवापत्यम् इति अण् गतं, छात्रः इति अण् अस्ति, तर्हि पुनरपि ग्लौचुकायनः इति रूपं भवति, पुनरपि ग्लौचुकायनः। तदेव आचार्यः वदति, किं पश्यतु, रूपद्वयं ग्लुचुकस्य अपत्यं ग्लौचुकायनि, ग्लुचुकायनेः युवापत्यं ग्लौचुकायनः, ग्लौचुकायनस्य छात्रः अपि ग्लौचुकायनः, ग्लौचुकायनस्य छात्रः अपि ग्लौचुकायनः। किमर्थं? पूर्वम् अण् मध्ये एक अण् आसीत्, तस्य लोपः जातः, तर्हि पुनः ग्लुचुकायनः जातः, तर्हि पुनः ग्लौचुकायनः जातः इति। एतत् सर्वं करणीयं, कोऽपि आवश्यकता अस्ति वा? ग्लौचुकायनः इति पूर्वं रूपं तु जातं, ततः साक्षात् अण् करोति चेदपि ग्लौचुकायन इत्येव भवति। ग्लौचुकायन इति शब्दः तत्र अण् लोपः न कृतः इति चिन्तयतु। ग्लौचुकायनस्य युवापत्यमिति अण् लोपः न कृतः, किं भविष्यति? किमपि न भविष्यति। ग्लौचुकायन शब्दात् अण् भवति चेदपि ग्लौचुकायन एव, सत्यं न? ग्लौचुकायनः इति शब्दः ग्लौचुकायन शब्दात् अण्, स्वर्णकारस्य लोपः भवति, अकारः अवशिष्येत, आदिवृद्धि तु आल्रेडि अस्ति एव तत्र, पुनः आदिवृद्धि इति तत् सम्भवः नास्ति, आदिवृद्धिः अस्ति एव, नकारस्य अकारलोपः यस्य इति च इति, तर्हि अवशिष्यते ग्लौचुकायन, अग्लौचुकायन। एतत् यूनिलुक् इति कृत्वा, यूनिलुक् इति नवीनं सूत्रं कृत्वा मध्ये युवापत्यस्य अण् प्रत्ययस्य लोपेन, लुक् लोपेन भवन्तः किं साध्यन्ते इति संशयः। रूपं तु ग्लौचुकायन एव प्राप्तं, पूर्वमपि ग्लौचुकायन, अत्रापि ग्लौचुकायन, अर्थात् ग्लुचुकायनस्य अपत्यम् अपि ग्लौचुकायनः, ग्लौचुकायनस्य छात्रः अपि ग्लौचुकायनः, समानः शब्दः, भेदः नास्ति। तदेव पश्यतु, वक्ष्यमाणः फिन्, ततः यूनि अण्, ग्लौचुकायनः, तस्य छात्रोऽपि ग्लौचुकायनः। तर्हि तत्र एषः संशयः। तर्हि यूनिलुक् इति सूत्रेण तत्र कः लाभः? एवं अण् प्रत्ययस्य लोपेन भवन्तः किं प्राप्नुवन्ति इति चेत् तस्य उत्तरमस्ति अग्रे, अणोलुकि वृद्धत्वाभावाद् छोना छहना इदानीं वदामः। तर्हि तत्र अण् प्रत्ययस्य लोपः भवति यूनिलुक् इति सूत्रेण। तेन किं भवति? आदिवृद्धि अपि गच्छति, आदिवृद्धि अपि तत्र न भवति, निमित्तापाये नैमित्तिकस्यापि अपायः। तर्हि इदानीं भवतां मूलशब्दः कः? ग्लुचुकायन, उ अस्ति न औ, ग्लुचुकायन इति अस्ति, औ नास्ति तत्र। औ नास्ति इति कृत्वा तत्र आदिवृद्धिः नास्ति, आदिवृद्धिः नास्ति चेत् तत्र वृद्धसंज्ञा नास्ति। एका संज्ञा अस्ति, वृद्धिर्यस्य अचामादेः तद्वृद्धम् इति सूत्रम्। किं सूत्रम्? वृद्धिर्यस्य अचाम् आदेः तद्वृद्धम् इति वृद्धसंज्ञा। वृद्धिसंज्ञा भिन्ना, वृद्धसंज्ञा भिन्ना।
वृद्धानां संज्ञा नास्ति एषा। वृद्धिवर्णः यस्य पदस्य आदौ वृद्धिवर्णः अस्ति चेत् तस्य अङ्कस्य वृद्धसंज्ञा भवति। वृद्धिः यस्य अचाम् आदेः इति, अर्थात् यस्य अङ्कस्य आदेः आदौ वृद्धिवर्णः अस्ति चेत् तस्य पदस्य वृद्धसंज्ञा भवति। यदि वृद्धसंज्ञा भवति तर्हि अत्र वृद्धाच्छः इति सूत्रेण छ प्रत्ययः भवितुम् अर्हति स्म। छ प्रत्ययः भवति अर्हति स्म। इदानीं पश्यतु, भवतां हस्ते ग्लौचुकायनः नास्ति, कारणम् अण् प्रत्ययस्य लोपः जातः। अण् प्रत्ययस्य लोपः जातः चेत् ग्लुचुकायन अस्ति। ग्लुचुकायन अस्ति चेत् किं न भवति, तत्र आदिवृद्धिः नास्ति। तत्र आदिवृद्धिः नास्ति इति कृत्वा तत्र किं भवति, वृद्धसंज्ञा नास्ति। वृद्धसंज्ञा नास्ति इति कारणेन वृद्धत्वाभावात् क्षोना इति पश्यतु, तत्र वृद्धत्वाभावात् छ प्रत्ययः न भवति। यदि वृद्धसंज्ञा अस्ति तत्र ग्लौचुकायन इति ग्लौ इति, तर्हि छ प्रत्ययः भवति। छ प्रत्ययः भवति चेत् रूपं भिन्नं गच्छति। छ प्रत्ययः भवति चेत् तस्य ये आदेशः भवति तद् भिन्नं रूपं भवति। ग्लौचुकायन इति रूपं न प्राप्नोति। अत्र तु अण् प्रत्ययः अस्ति। अण् प्रत्ययः अस्ति इति कृत्वा तत्र किं भवति, अण् लुक् भवति। अणः लुक्, तदेव सर्वत्र विवक्षा वदति। विवक्षिते विवक्षिते इति वदति। प्रत्ययस्य आगमनानन्तरं न, प्रत्यययोजनानन्तरं न, प्रत्ययः कः भवति इति विवक्षा। विवक्षाधारेण अत्र भेदः भवति। सर्वत्र भवन्तः पश्यन्तु, अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते, यत्र विवक्षा भवति तत्र अयं लोपः भवति। अन्यथा तु छ प्रत्ययः पूर्वमेव आयाति। भवतां हस्ते किं रूपमस्ति, ग्लौचुकायनः। यदि भवन्तः मनसि विवक्षा, इदानीम् अहम् एतेन सह अण् प्रत्ययं योजयामि अस्मिन् अर्थे, तत्र विवक्षा अस्ति चेत् अत्र लुक् लोपः जातः। विवक्षिते इव प्रत्ययस्य लुक् लोपः जातः। तदनन्तरं तत्र कः प्रत्ययः भवति, अण् प्रत्ययः भवति, ग्लौचुकायनः इति रूपं भवति। इति सः वस्तुतः एतस्य लाभः। अन्यथा ग्लौचुकायनः इति तु भवति स्म, परन्तु तस्य छात्रः इत्यर्थे अनिष्टं रूपं भवति स्म। तत्र अनिष्टरूपं भवति स्म। ग्लौचुकायनः इति न भवति स्म। तदर्थं सूत्रे किमुक्तं, तदर्थं सूत्रे एतस्य सूत्रस्य लाभः, एतस्य सूत्रस्य प्रयोजनं तत्र अस्ति। अणो लुकि, एतदेव महत्वपूर्ण वाक्यम्। अणः लुकि वृद्धत्वाभावात् क्षोण, अर्थात् अणः लुकि इत्युक्ते युवापत्यम् इति यः अण् प्रत्ययः, तस्य अण् प्रत्ययस्य लुक् लोपे ग्लुचुकायनः इति शब्दः जातः। तस्य ग्लुचुकायन शब्दस्य वृद्धत्वाभावात्, ग्लुचुकायन शब्दस्य वृद्धसंज्ञाभावात्, वृद्धत्वाभावात् इत्युक्ते वृद्धसंज्ञाभावात् ग्लुचुकायन जातः। तत्र आदिवृद्धिः नास्ति, आदौ वृद्धिवर्णः नास्ति। वृद्धिवर्णः नास्ति चेत् वृद्धसंज्ञा नास्ति। वृद्धत्वाभावात् किं न भवति, छ प्रत्ययः न भवति इत्यर्थः। छ प्रत्ययः यदि भवति स्म तर्हि ग्लौचुकायन इति रूपं न भवति स्म, भिन्नग्लौचुकायनेय इत्यादि रूपं भवति स्म। तर्हि तन्न इति एतस्य ज्ञातमिति मन्ये, सर्वैः अवगतं स्यात्। अग्रे गच्छामः। आम्। अग्रिमम् अस्ति, अग्रिमं सूत्रं पठतु। पैलादिभ्यश्च, पैलादिभ्यश्च इति सूत्रं। पैलादिभ्यः च, पैलादिभ्यः इति गणः, पैलादिभ्यः
पैलादिभ्यः इति गणः अस्ति तत्र गणपाठं पश्यतु गणपाठे पैलादिगणः अस्ति तत्र तत्र अनन्तरं भवन्तः द्रष्टुं शक्नुवन्ति तत्र केचन ऋषिवाचकाः शब्दाः इत्यादिकं सन्ति पैलो नाम ऋषिः पैलादिगणे बहवः शब्दाः सन्ति पैलः आङ्गः इत्यादि शब्दाः सन्ति तदनन्तरं भवन्तः गणपाठं द्रष्टुं शक्नुवन्ति यदि कोऽपि गणपाठं गणे स्थापयति चेदपि वदति गणपाठं गणे स्थापयतु गणपाठस्य गणः न अस्माकं वाट्सप् गणे स्थापयतु इति अर्थः अन्विष्य तद् भवताम् अद्यतन होम्वर्क् अस्ति पैलादिभ्यश्च इति सूत्रं तत्र एतस्मिन् सूत्रे अपि यूनिलुक् इति सूत्रं वयम् अत्रापि अनुवर्तयामहे यूनिलुक् इति सूत्रस्य अत्र अनुवृत्तिः भवति विधिसूत्रं पैलादिभ्यश्च इति विधिसूत्रं यूनिलुक् इति सूत्रस्य अनुवृत्तिः अस्ति अत्र तेन एभ्यः इत्युक्ते पैल आदिगणपठितशब्देभ्यः इत्यर्थः पैलादिभ्यः एभ्यः इत्युक्ते पैलादिगणपठितशब्देभ्यः पैलादिगणः तस्मिन् ये शब्दाः भवन्ति तेभ्यः शब्देभ्यः युव प्रत्ययस्य लुक् पूर्वोक्त तदेव अनुवर्तते अत्रापि युव प्रत्ययस्य लुक् भवति किञ्चित् दीर्घा प्रक्रिया अत्रापि आचार्यः कठिनाः प्रक्रियाः आदौ वदन्ति तदनन्तरं सरलं प्रति गच्छति तर्हि ये छात्राः पठितुं न इच्छन्ति ते पूर्वमेव निर्गताः भवन्ति अनन्तरं बुद्धिमन्तः अग्रे गच्छेयुः इति आचार्यस्य आशयः तर्हि अत्र सर्वकठिनरूपाणि आदौ दत्तानि सन्ति तदनन्तरं पुनः सरलरूपाणि भवन्ति सो तर्हि यदा स्टार्टिङ्ग् सहनं कर्तुं ते शक्नुवन्ति ते अग्रे गच्छन्ति यदि स्टार्टिङ्ग् मध्ये सहनं न भवति ते निर्गताः भवन्ति इति आचार्यः अपि कुत्रचित् एवमेव चिन्तयति पश्यतु युवप्रत्ययस्य लुक् लोपः भवति पश्यतु तत्र कथं भवति इति प्रक्रियां पश्यामः अस्माकं शब्दः अस्ति पैलः इति पिता अपि पैलः पुत्रः अपि पैलः पिता पुत्रश्च पैलः पिता पुत्रश्च इति द्वयमस्ति तत्र पैलः इति कश्चन गोत्रविशेषः तस्मिन् गोत्रे जातः पैलः पीला इति अस्ति पीला इति मूलशब्दः वस्तुतः पीला इति स्त्रीलिङ्गशब्दः इति कृत्वा स्त्रीभ्यो ठक् इति ठप् प्रत्ययः भवितुम् अर्हति तत्र स्त्रीभ्यो ठक् इति सूत्रं तत्र भवितुम् अर्हति कुत्र पीला इति शब्दात् तत्र तस्य पीला इत्यस्य अपत्यं पीला गोत्रे जातः इत्यर्थे ठक् प्रत्ययः भवितुम् अर्हति परन्तु तस्य अपवादरूपेण पीलाया वा इति सूत्रं किं सूत्रं तत्र दृश्यते पीलाया वा इति सूत्रेण अण् प्रत्ययः विधीयते तर्हि पीला इति शब्दः पीलायाः गोत्रापत्यम् इत्यर्थे पीला शब्दात् अण् प्रत्ययः पीला अण् नकारस्य संज्ञालोपः नित्तस्ति इति कृत्वा आदिवृद्धि तद्धिते श्वचामादेः पैल आदिवृद्धि भवति चेत् इकारस्य वृद्धि भवति चेत् ऐ पैल यस्य इति च इति पैलशब्दस्य लकारोत्तर अकारस्य लोपः पैलशब्दस्य अन्तिम अकारस्य लोपः तर्हि पैल पैल इति शब्दः इत्युक्ते पैल इत्युक्ते
पीला इति गोत्रे जातः इत्यर्थः पैलः। इदानीं तस्य पुनः पैलस्य अपत्यं युवा इत्यर्थे किं भवति? पैलस्य अपत्यं युवा इत्यर्थे तत्र एकं सूत्रं दृश्यते, अणोद्व्यचः इति एकं सूत्रं। किमस्ति? अणोद्व्यचः इति एकं सूत्रं। तेन सूत्रेण फिन् इति प्रत्ययः विधीयते। कस्मिन् अर्थे? कस्मिन् अर्थे? पैलस्य युवापत्यम् इत्यर्थे। पैलस्य इत्युक्ते पैलस्य युवापत्यम् इत्युक्ते पैलः प्रपितामहः, पैलस्य पुत्रः, तस्य पुत्रः, तस्य पुत्रः इति पैलस्य युवापत्यम्। पैलः इति फोर्थ श्रेणी, ततः पुत्रः तृतीयः, ततः द्वितीयः, ततः प्रथमः इत्युक्ते एवं तत्र युवसंज्ञा भवति, युवप्रत्ययः इति। तर्हि पैलस्य युवापत्यम् इत्यर्थे अणोद्व्यचः इति सूत्रम्। एतत् सर्वं सूत्रम्, एतानि सर्वाणि सूत्राणि अग्रे विशेषतया पठितुं सन्ति, सन्दर्भानुसारम् अत्र उक्तम्। अणोद्व्यचः इति सूत्रेण तत्र किं भवति? पैलशब्दात् फिञ् प्रत्ययः भवति। फिञ् इति प्रत्ययः भवति। पैलशब्दात् फिञ् इति प्रत्ययः। तर्हि किं भवति तत्र? तर्हि पीलायाः वा इति अण्, तस्माद् अणोद्व्यचः इति फिञ्, तस्य लुक्, तस्य इदानीम् अनेन सूत्रेण लुक् संज्ञा, लुक् लोपः भवति। पैलादिभ्यश्च इति सूत्रेण युवप्रत्ययस्य लुक् लोपः। तर्हि पैल इति शब्दात् फिञ् प्रत्ययः भवति चेदपि तत्र फिञ् इत्यस्य लुक् लोपः भवति। अन्यथा फिञ् प्रत्ययस्य फकारस्य आयने आदेशः भूत्वा पैलायन इति रूपं भवति स्म। यदा ग्लुचुकायन इव, ग्लौचुकायन इव अत्र पैलायन इति रूपं भवति स्म, परन्तु तथा रूपं नास्ति, पैलः इत्येव अस्ति। तदेव फिञ् प्रत्ययेन पैलः इति तस्य लुक्। तर्हि पैलः पिता, पैलः पुत्रश्च। पैलस्य विवापत्यम् इत्यर्थे द्वयोरपि अर्थयोः शब्दः एकः एव। पैलः पिता, पैलः एव पुत्रः इत्युक्ते तत्र भेदः नास्ति। किमर्थम् इत्युक्ते तत्र प्रत्ययस्य लोपः जातः। अणोद्व्यचः इति फिञ् प्रत्ययस्य लुक् लोपः भवति। तद्राजाच्च अणः इति एकं गणसूत्रमस्ति, तदिदानीं किञ्चित् पार्श्वे स्थापयतु। यदा समयानुसारम् अहं पुनः विवरणं करिष्यामि। तदिदानीम् अहं न विवरणं करोमि, तद् किञ्चित् पार्श्वे तिष्ठतु। अनन्तरम् अपरमपि एकम् उदाहरणं दत्तमस्ति तत्र, तदस्ति आङ्गः इति शब्दः। आङ्गः इति शब्दः, आङ्गः इति अङ्गदेशस्य राजा अङ्गः, तस्य अङ्गस्य गोत्रापत्यम् इत्यर्थे। तदेव पश्यतु, तत्र एकं सूत्रमस्ति, अत्र मनोरमायां स्यात् तत् सूत्रं पश्यतु। पूर्णसूत्रमत्र नास्ति,